Welcome to EPG Pathashala. EPG Pathashalaya कृते हार्दं स्वागतं ब्रूमः. जे रामकृष्णः इति अस्मन्नामधेयं तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि. सम्प्रति वैयाकरणसिद्धान्तलघुमञ्जूषाम् आश्रित्य यत् पञ्चदशं पत्रं वर्तते तत्र नैयायिकोक्त अपादानत्व निराकरणम् इत्यंशम् आश्रित्य पाठः प्रचलिष्यति. अस्य पाठस्य मुख्याः अंशाः सन्ति यथा आदौ प्रस्तावना, ततः परम् उपोद्घातः, अपादानम् उत्तराणि कारकाणि बाधन्ते इति सिद्धान्तस्य विस्तरेण निरूपणं, कारकपञ्चम्याः विभागः अर्थः इति नैयायिकानां मतं, ततः नैयायिकमत निराकरणं, नैयायिकरीत्या वृक्षात् त्यजति इति प्रयोगवारणं, वैयाकरणरीत्या तद्वारणोपायः, अन्ते पाठस्य सारः इत्येवम् अस्य पाठस्य मुख्याः अंशाः भवन्ति. आदौ प्रस्तावना अस्य पाठस्य क्रियते. अतीते पाठे नागेशरीत्या किं नाम ध्रुवत्वम् इति परिष्कृतं. नाम दीक्षितादिभिः यद्ध्रुवत्वमुक्तं तन्निराकरणपूर्वकं नागेशमोपाध्यायेन स्वीयं ध्रुवत्वं यदुक्तं तद्विचारः कृतः अतीते पाठे. एवं परस्परस्मान्मेषावपसरतः इत्यत्र भट्टोजिदीक्षिताद्रीत्या अपादानत्वं न प्राप्नोति इति हेतोः तन्मतनिराकरणपूर्वकं नागेशसिद्धान्तानुसारेणैव तत्र अपादानत्वं साधनीयम् इति च तत्र प्रस्तुतम्. तदनन्तरं परस्परान्मेषावपसरतः इत्यत्र नागेशोक्तरीत्या एव अपादानत्वसाधने महाभाष्यं तथा वाक्यपदीयस्था कारिका च अनुकूलतया प्रदर्शिता. ततः प्रसंगात् नेरणौ इति सूत्रार्थविचारः किञ्चिद् कृतः. एवमेव स्वरूपसूत्रभाष्यप्रस्तावना अपि तत्र विहिता. एवमाद्याः अंशाः अतीते पाठे प्रवृत्ताः. सम्प्रति नैयायिकमतनिराकरणपूर्वकं नाम अपादानत्वविषये नैयायिकानां यद्मतं वर्तते तन्मतनिराकरणपूर्वकं वैयाकरणमतं सिद्धान्तत्वेन स्थाप्यते. अस्मिन् पाठे अपादानम् उत्तराणि कारकाणि बाधन्ते इत्यंशः विस्तरेण निरूपयिष्यते. विभागः पञ्चम्यर्थः इति नैयायिकादीनां मतं, तेषां समन्वयः, तेषां मतस्य निराकरणञ्च. एवं वृक्षात् त्यजति इति प्रयोगस्य नैयायिकरीत्या समर्थनं, किन्तु सः प्रयोगः न भवति. तन्निराकरणपूर्वकं वैयाकरणरीत्या तत्र द्वितीया विभक्तिसाधनं वृक्षं त्यजति इत्येव भवति, न तु वृक्षात् त्यजति. ततः पाठस्य सारः इत्येवं रीत्या अस्य पाठस्य उपोद्घातत्वरूपेण एते अंशाः प्रस्तुताः संक्षेपेण. धात्वर्थे प्रकृतत्वञ्च न शब्दोपात्तं किन्तु विवक्षितत्वमात्रम् अत एव धनुषा विध्यतीत्यत्र अपादानसंज्ञां बाधित्वा करणसंज्ञेति भाष्योक्तं संगच्छते.
शरनिस्सरणं प्रति अवधिभावोपगमेनैव व्यधने करणताभ्युपगमेन उभयोरपि निमित्तनिमित्तिभावेन स्थित्या युगपत् उभयविवक्षायां विप्रतिषेधोपपत्तेः एवमन्यत्रापि बोध्यं कांस्यपात्र्याम् अन्नं भुङ्क्ते इत्यस्य तत्र स्थितमन्नं ततः उद्धृत्य भुङ्क्ते इत्यर्थः इति तत्राप्युभयविवक्षा इति नागेशोपाध्यायस्य पंक्तयः एतासां पंक्तीनां द्वारा अपादानम् उत्तराणि कारकाणि बाधन्ते इति सिद्धान्तः सुष्ठु निरूपितः। पूर्वं प्रकृतधातुपात्तविभाग अनाश्रयत्वम् अपादानत्वम् इत्यपादानलक्षणमुक्तम्। अत्र लक्षणे प्रकृतत्वं नाम तदर्थकत्वेन शब्दोपात्तत्वम् इति नार्थः, किन्तु विवक्षितत्वमात्रं नाम धात्वन्तरार्थस्यापि अर्थात् अन्यः यो धातुः तस्य यः अर्थः तदर्थस्यापि प्रकृतधात्वर्थत्वेन स्वीकारः तद्भवति। विवक्षितत्वमात्रम् इत्युक्ते प्रकृतधात्वर्थः तिष्ठतु, अन्योपि धात्वर्थः अत्र स्वीक्रियते। अत एव धनुषा विध्यति इत्यादीनां प्रयोगाणां सिद्धिः। वस्तुतः अत्र धात्वर्थः कः उक्तः इत्युक्ते धनुर्निःसृत शरकर्णक वेधनं धात्वर्थः इति। एवञ्च ताडनमात्रं व्यदधातोः अर्थः अत्र नास्ति, किन्तु निस्सरणपूर्वकं ताडनम्। अत एव धनुर्निःसृत शरकर्णक वेधनं धात्वर्थः इत्युक्तम्। शरनिस्सरणे धनुः अवधिः, शरद्वारा व्यधने धनुः करणञ्च। एतावता एकस्यैव धनुषः अपादानताप्यस्ति एवं करणताप्यस्ति। कथं? शरनिस्सरणे धनुः अवधिर्भवति, शरद्वारा व्यधने तदेव धनुः करणं भवति। अत्र इदानीं धनुषा विध्यति इत्यत्र करणत्वं साध्यते। पूर्वोक्तरीत्या धनुषः अपादानत्वं करणत्वं च युगपत् प्राप्तम्। अवधित्वाभावे करणत्वमेव न। अत्र किञ्चित् विलोक्यतां। धनुषा विध्यति इत्युक्ते धनुषः करणत्वं तत्र दृश्यते तृतीया विभक्तेः श्रवणात्, करणे तृतीया इति। किन्तु इदं करणत्वं कथमागतम् इत्युक्ते अवधित्वं निमित्तीकृत्यैव करणत्वमागतम्। धनुषः अवधित्वाभावे तस्य करणत्वमेव न स्यात्। अत्र दृष्टान्तः दीयते, न हि दण्डादिना इव धनुषा विध्यति, दण्डेन विध्यति, दण्डेन ताडयति इति यथा तद्रीत्या धनुषा विध्यति इत्यत्र प्रयोगः न। कुतः इत्युक्ते निस्सरतः शरस्य नाम निस्सरन् धनुषः सकाशात् निस्सरण्यः शरः तस्य अवधित्वम् अनुभूतं, धनुस्तत्र करणम्। एतावता संज्ञाद्वयमत्र प्राप्तम्, अपादानता करणता च। तदानीं विप्रतिषेधे परं कार्यम् इति सूत्रानुसारेण परमेव भवति। नाम भवतु करणतापि भवतु अपादानता अपि भवतु इत्युक्ते न। आ कडारादेका संज्ञा इत ऊर्ध्वं कडारः कर्मधार इत्यतः प्राक् एकस्य एकैव संज्ञा ज्ञेया या परा अनवकाशा च इत्युक्तत्वात् अत्र परत्वात् करणत्वमेव भवति।
एतावता किं जातम् अपाययुक्तत्वाच्च अपादानता साधकतमत्वाच्च करणता च प्राप्त तदानीं धनुषा विद्यते इत्यत्र आकडारादेका संज्ञा इति रीत्या परत्वात् विप्रतिषेधे परगसूत्रसाहाय्येन परत्वात् अत्र करणत्वे भवति। अत एव वाक्यपदीये भर्तृहरिणा श्रीमता प्रोक्तं धनुषा विद्यतीत्यत्र विनापाय विवक्षया कारणत्वं यतो नास्ति तस्मात् तदुभयं सहा इति जागृत्या आलोच्यतां। धनुषा विद्यते इत्यत्र सुस्पष्टं वर्तते। नाम धनुषा विद्यते इत्यस्मिन् प्रयोगे अपायविवक्षया विना इत्युक्ते अपायत्वम् अस्वीकृत्य कारणत्वमेव नास्ति। एतावत् किं जातम् अपायत्वं कारणत्वम् इति तस्मात् तदुभयं सः तस्मात् कारणात् उभयमपि सः इत्युक्ते युगपदे एव प्राप्तं। नाम अपादानत्वं करणत्वम् एतदुभयं सकृदेव प्राप्तं। तदानीं परत्वा तत्र करणसंज्ञा एव भवति। तेन करणसंज्ञानमित्तिका तृतीया विभक्तिः प्रवर्तते इति श्रीमतः भर्तृहरेः आशयः। न केवलं धनुषा विद्यते इत्यत्रैव व्यवस्था, अन्यत्रापि शक्तिद्वयसम्भवः यत्र यत्र अस्ति तत्र सर्वत्रापि विप्रतिषेधस्य आश्रयणं कर्तव्यं। यथा कांस्यपात्र्याम् अन्नं भुङ्क्ते इति प्रयोगः। अत्र भुङ्क्ते इत्युक्ते भुजधातोः भोजनं मात्रं नार्थः। किं तर्हि उद्धरणान्तर्भावेण भुजधातोः अन्नस्य अदनम् अदभक्षणे अन्नस्य भक्ष एतावत् न केवलं भक्षणमर्थः किन्तु उद्धरणान्तर्भावेण अन्नस्य अदनम् अर्थः। अत एव कांस्यपात्र्याः पात्री इति ईकारान्त स्त्रीलिङ्गशब्दः ततः अन्नमुद्धृत्य भुज्यते इति लोके व्यवहारः। कांस्यपात्र्यामन्नं भुङ्क्ते इत्युक्ते कांस्यपात्र्याः अन्नमुद्धृत्य भुज्यते इति। एवञ्च अपादानता आधारत्वाद् अधिकरणता च प्राप्ता। पूर्वं किमुक्तं धनुषा विद्यते इत्यत्र अपादानता एवं साधकतमत्वात् करणता च प्राप्ता इति। तद्वदत्रापि कांस्यपात्र्यामन्नं भुङ्क्ते इति प्रयोगेपि अपादानता प्राप्ता आधारत्वाद् अधिकरणता च प्राप्ता। तत्र पूर्वोक्तया रीत्या अवधित्वाभावे अधिकरणत्वमेव न पूर्वं धनुषा विद्यते इत्यादौ इत्युक्तं भर्तृहरिणा। अतः न केवलं धनुषा विद्यते इत्यत्रैव अत्रापि कांस्यपात्रामन्नं भुङ्क्ते इत्यत्रापि अधिकरणत्वं प्राप्तम् इत्युक्ते अधिकरणत्वस्य निमित्तं भवति अवधित्वम् अपादानत्वम्। अतः अवधित्वाभावे अर्थात् अपादानत्वाभावे अधिकरणत्वं नैव। एतावत् यदा उभयं प्राप्तं तदानीं परत्वात् अधिकरणता भवति कांस्यपात्र्याः। यदा अधिकरणत्वं तदानीं सप्तमी अधिकरणसूत्रेण अधिकरणसंज्ञानवित्तिका सप्तमी विभक्तिः तत्र प्रवर्तते। एवमेव अन्यत्रापि उदाहरणं यथा गां दोग्धिपयः इति वर्तते। अत्र अपाययुक्तत्वात् अपादानता प्राप्नोति। विभागानुकूलव्यापारानुकूलव्यापारार्थकत्वं धातोः स्वीक्रियते। पूर्वमुक्तं धात्वन्तरार्थान्तर्भावेण इति। अतः केवलं दोग्धि इत्युक्ते दुग्धात्वर्थः विभागानुकूलव्यापारः इत्येव न, किन्तु विभागानुकूलव्यापारानुकूलव्यापारार्थकत्वं धातोः स्वीक्रियते। तेन कर्तृनिष्ठव्यापारजन्यफलाश्रयत्वात् कर्मत्वं प्राप्नोति गोः। एवं
विभागनिरूपित अवधित्वविवक्षावशात् अपादानतापि प्राप्ता तदानीं किं कर्तव्यं परत्वात् कर्मसंज्ञा तन्निमित्तगा द्वितीया च अत्रापि इदं न विस्मर्तव्यं कर्मसंज्ञा अत्र प्राप्ता इत्युक्ते कर्मसंज्ञायाः निमित्तम् अपादानतैव एतावत् त्रिष्वपि स्थलेषु धनुषा विद्यते इत्यत्र धनुषः करणत्वमस्ति इत्युक्ते तत् करणत्वम् अपादानत्वमूलिका एवं कांस्यपात्र्यामन्नं भुङ्क्ते इत्यत्र कांस्यपात्र्या अधिकरणत्वमस्ति इत्युक्ते तत् अधिकरणत्वम् अपादानमूलकमेव एवं गान्धोग्धिपयः इत्यत्र गोः यत् कर्मत्वं तदपि अपादानमूलकमेव इत्येवं रीत्या अत्र सर्वत्रापि अपादानम् उत्तराणि कारकाणि बाधन्ते इति नियमानुसारेण धनुषा विद्यते इत्यत्र अपादानतां बाधित्वा करणसंज्ञा कांस्यपात्र्यामन्नं भुङ्क्ते इत्यत्र अपादानतां बाधित्वा अधिकरणसंज्ञा गान्धोग्धिपयः इत्यत्र अपादानतां बाधित्वा कर्मसंज्ञा एवं तत्तत् संज्ञानिमित्तिकाः तास्ताः विभक्तयश्च प्रवर्तन्ते इत्येवं रीत्या तत्र एतावता विवक्षातः कारकाणि भवन्ति इति एवमेव तत्र विभक्तीनां व्यवस्थायां परत्वात् व्यवस्था कर्तव्या अपादानमुत्तराणि कारकाणि बाधन्ते इति च नियमः अत्र स्वीकृतः विस्तरेण प्रतिपादितः एवं स्थिते अत्र एतावत् अयं प्रघट्टकः समाप्तः एवं स्थिते इदानीम् अत्र शङ्का अस्ति श्रीमता भट्टोजीदीक्षितेन वैयाकरणमतोन्मज्जनम् इति नाम्ना कश्चन ग्रन्थः प्रणीतः तत्र 74 कारिकाः सन्ति एतासां कारिकाणाम् उपरि श्रीमता कौण्डभट्टेन व्याकरणभूषणम् इति भूषणसारः इति च द्वौ ग्रन्थौ लिखितौ तत्र वैयाकरणभूषणसारे सुवर्थविचारे अयं श्लोकः अस्ति इयं कारिका अस्ति यथा आश्रयोऽवधिरुद्देश्य सम्बन्धशक्तिरेव वा यथा यथं विभक्त्यर्था सुपाङ्कर्मेति भाष्यतः अत्र आश्रयः अवधिः उद्देश्यः सम्बन्धः शक्तिः इति यथा यथं विभक्त्यर्थाः सुपाङ्कर्मेति भाष्यतः इति सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङाम् इति बहुषु बहुवचने सूत्रे भाष्यं भवतु सम्प्रति पञ्चमी विभक्तेः अर्थः कः इत्युक्ते अवधिः पञ्चम्यर्थः इति इतः कारिकातः लभ्यते किन्तु नागेशमते तु अपादानशक्तिमत्वं पञ्चम्यर्थः इत्युच्यते एतावता प्राचीनकारिकार्थस्य विरुद्धतया इदं मतं वर्तते किल एतावता कारिकया सह विरोधः अस्ति इति शङ्का तदानीम् उक्तं भोः अपादानत्वशक्त्याश्रयः एव अवधिः इत्युच्यते अवधिर्नाम न कश्चिदयम् आकाशादागतः किन्तु अपादानत्वशक्त्याश्रयः एव अवधिः अतः न दोषः इति या शङ्का तस्याः वारणं कृतम् एवं स्थिते नैयायिकमतरीत्या कारकपञ्चम्याः अर्थः कः इति चेत् तत्र शब्दशक्तिप्रकाशिकायाम् इयं कारिका वर्तते यथा क्रियाधर्मिणि यस्वार्थः पञ्चम्या विग्रहस्तथा अनुभावः कारकं तत् अपादानसंज्ञकम् इति यद्धातूपस्थाप्य यादृशार्थधर्मिकान्वयबोधप्रकारः यः पञ्चम्यर्थः सः तद्धातूपस्थाप्य तादृशक्रियायाम् अपादानम् इति अपादानलक्षणं ते वदन्ति धातूपस्थाप्य
पतने न वृक्षात् पर्णं पतति इत्यत्र धातु न उपस्थाप्यं यत् पतनं तस्मिन् पतने विभागः स्वानुकूलसम्बन्धेन प्रकारः भवति। एतावता पंचमी विभक्त्यर्थः कुत्र वृक्षात् पर्णं पतति इत्यादिषु स्थलेषु पंचमी विभक्त्यर्थः यः विभागः अयं विभागरूपः अर्थः स्वानुकूलत्वसम्बन्धेन तत्र धातु उपस्थाप्य पतने प्रकारः भवति। अतः तदेव अपादानत्वम् एवञ्च विभागः पंचम्यर्थः इति नैयायिकानां सिद्धान्तः। अत्र यत्तु विभागः पंचम्यर्थः आश्रयत्वं प्रकृतिप्रत्ययार्थयोः संसर्गः विभागस्य जन्यजनकभावेन धात्वर्थे अन्वयः यद्वा विभागः आश्रयश्च पंचम्यर्थः इति तन्न। नाम अत्र मतद्वयं वर्तते। इतः पूर्वमुक्तं विभागः पंचम्यर्थ इति नैयायिकानाम् आशयः। आश्रयत्वं प्रकृतिप्रत्ययार्थयोः संसर्गः विभागस्य जन्यजनकभावेन धात्वर्थे अन्वयः इति तेषां मतम्। एवं स्थिते यद्वा विभागः आश्रयश्च पंचम्यर्थः इति कौण्डभट्टस्य आशयः तदुभयमपि अत्र निराक्रियते। न केवलं नैयायिकानां मतमत्र निराक्रियते, कौण्डभट्टस्यापि मतं निराकृतन्न। वृक्षापादानक इत्येवं बोधानुभवात्। अस्य विवरणमग्रे दास्यते। वृक्षाद् विभजते इत्यादौ विभागस्य बोधावृत्त्यापत्तेश्च तत्र अपादानस्यैव पंचम्यर्थत्वे वृक्षाद् विभजते इत्यादौ विभागस्य बोध आवृत्त्यापत्तेश्च तत्र अपादानस्यैव पंचम्यर्थत्वे किमर्थजरतीयेन आद्ये प्रकृत्यर्थ विभक्त्यर्थयोः तत्क्लिप्तस्य अभेदान्वयस्य त्यागापत्तिश्च इति लघुमञ्जूषायां याः पङ्क्तयः इदानीम् उक्ताः एतासां पङ्क्तीनां सारः कः इत्युक्ते नैयायिकैः अपादानलक्षणं यदुच्यते यच्च विभागः आश्रयस्य पंचम्यर्थ इति यदुच्यते कौण्डभट्टेन तदुभयं निराकरिष्यते। वृक्षापादानकः पतनानुकूलः व्यापारः इत्येव वैयाकरणानाम् अनुभवः। नाम नैयायिकानां मते वृक्ष अपादानकः इति नास्ति। किं तर्हि वृक्ष विभागः पंचम्यर्थे इत्युक्तं नाम वृक्ष विभागकः इति स्यात्। अतः तेषाम् अनुभवः तथा तिष्ठतु, किन्तु वैयाकरणानां स्वीयः अनुभवः कः इत्युक्ते वृक्ष अपादानकः पतनानुकूलव्यापारः इत्येव अर्थः भवति। वृक्षात् पर्णं पतति इत्यत्र सैव अनुभवः अस्ति। अतः पंचम्याः नाम कारकपञ्चम्याः अपादानत्वमेव अर्थः न तु विभागः। वृक्षाद् विभजते इत्यत्र पंचम्याः विभागार्थकत्वं तन्मते सिद्धम्। धातोर्पि विभागार्थकत्वे विभागद्वय विषय बोधापत्तिः। नाम इदानीं क्लेशः कः इत्युक्ते भोः नैयायिकाः वृक्षात् पर्णं पतति इत्यत्र भवन्तः वदन्ति पंचम्याः विभागः अर्थः भवतु। तर्हि वृक्षाद् विभजते इत्यत्र पंचमी श्रूयते, विपूर्वकभजधातुरपि श्रूयते। तर्हि विभजते इति सुष्ठु तत्र स्पष्टं श्रूयते इति हेतोः विपूर्वकभजधातोरपि विभागः इत्यर्थः। एवं पंचम्याः विभागः इत्यर्थः भवद्भिरुच्यते वा? यदि तथा उच्यते चेत् विभागद्वयविषयकबोधापत्तिः
एवं रीत्या उक्तार्थः न प्रयोगः। नाम विभजते इत्यनेनैव विभागरूपे अर्थे सिद्धे सति पञ्चम्याः प्रयोगः न स्यात्, अथवा भवदुक्तरीत्या पञ्चाम्या एव विभागरूपे अर्थे सिद्धे सति विभजते धातोः प्रयोगः न स्यात् इति। तदानीं ते कदाचित् एवं वदेयुः, धात्वर्थता अनवच्छेदक विभागः पञ्चम्यर्थः पतत्यादि समभिव्याहारे भवति भोः, वृक्षात् पर्णं पतति इत्यादिषु स्थलेषु तु पतधातुना विभागः नोच्यते इति हेतोः धात्वर्थता अनवच्छेदक विभागः पञ्चम्या तत्र उच्यते। विभजते इत्यत्र तु विभागस्य धात्वर्थतावच्छेदकतया न तत्र पञ्चम्याः शक्तिः। नाम द्वेधा एते कल्पयन्ति। कथमित्युक्ते यत्र विपूरकपजधातुः स्वीक्रियते तत्र धातोरेव विभागः अर्थः, यत्र तु विपूरकपजधातुः न सुरेधा वृक्षात् पर्णं पतति इत्यत्र तत्र पञ्चम्याः, नाम एकत्र तु पञ्चम्याः अर्थः विभागः, अपरत्र तु सः पञ्चम्याः अर्थः नास्ति धातोरर्थः इत्येवं रीत्या ते वदन्ति। अतः न दोषः इति ते वदेयुः। किन्तु अर्धजरतीयत्वात् तदुक्तं न न्याय्यम्। किमिदम् अर्धजरतीयम् इत्युक्ते अत्र प्रसङ्गात् अर्धजरतीयस्वरूपं वर्ण्यते। अणियोर्णारशयोर्गुरूपोत्तमयोः शङ्गोत्रे इति शङ् प्रत्ययविधायकसूत्रमिदम्। अत्र भाष्ये अयं न्यायः प्रस्तुतः। तत्र काचन पङ्क्तिः वर्तते, न चेदानीम् अर्धजरतीयं लभ्यं वृद्धिर्मम भविष्यति स्वरो न इति। नाम पूर्वपक्षिणः अत्र प्रसङ्गः कः इति इदानीं विस्तरभयाद् विरम्यते। पूर्वपक्षी वदति वृद्धिः भविष्यति स्वरस्तु न भविष्यति इति। न वृद्धिरङ्गीकृता चेत् स्वरोऽपि अङ्गीकर्तव्य एव इति। तद्यथा अर्धं जरत्याः कामयते अर्धं न इति भाष्यकारैः उक्तम्। एतावत् भाष्यकाराणाम् अत्र पङ्क्तित्रयं कथमित्युक्ते न चेदानीम् अर्धजरतीयं लभ्यं वृद्धिर्मम भविष्यति स्वरो नेति, तद्यथा अर्धं जरत्याः कामयते अर्धं न इति तैः उक्तम्। अत्र कैयटः समासाच्च तद्विषयात् इति सूत्रेण अर्धजरति इति शब्दात् छ प्रत्ययः प्रवर्तते। तेन छ स्थाने आयनेयी नीयः पडगजगां प्रत्ययादेन सूत्रेण ई आदेशे सति अर्धजरतीयम् इति लभ्यते। स वदति मुखं न कामयन्ते अङ्गान्तरन्तु कामयन्ते इति। अतः पतत्यादियोगे तु विभागः पञ्चम्यर्थः, विभजते इत्यत्र तु अपादानं पञ्चम्यर्थः इति यदुक्तं नैयायिकैः तत् अर्धजरती इव अर्धजरतीयम्। अर्धजरती तत्र विग्रहः भवति अर्धजरती इव अर्धजरतीयं। नाम स्वीक्रियते चेत् उभयत्रापि स्वीक्रियते, न तु पतत्यादियोगे तु पञ्चम्यर्थः विभागः, विभजते इत्यत्र अपादानं पञ्चम्यर्थः इति अर्धजरतीयमेव इति नागेशोपाध्यायस्य आशयः। अनन्तरं वृक्षात् पर्णं पतति इत्यत्र समन्वयः क्रियते अपादानसंज्ञयः। वृक्षात् पर्णं पतति, पतेः विभागजन्यसंयोगः अर्थः। तत्र विभागे पञ्चम्यर्थः विशेषणं, प्रकृत्यर्थश्च प्रत्ययार्थे अन्वेति। वृक्षरूप अपादानक विभागेत्यादि रीत्या बोधः। वस्तुतः अपादानीय पर्णकर्तृकं पतनम् इति बोधः। वृक्षात् भूमिं पर्णं पतति, अत्र विभागजन्य संयोगानुकूलः व्यापारः धात्वर्थः
विभागश्च फलतावच्छेदकः इत्येवं रीत्या वृक्षात् पर्णं पतति इत्यत्र नागेशोपाध्यायेन समन्वयः कृतः। एवम् आशयः भवति पतुलगतौ इति धातोः विभागजन्य अधोदेश संयोगः अर्थः। अस्मिन् अर्थे अयं धातुः अकर्मकः। कुत्र वृक्षात् पर्णं पतति इत्यत्र यः पतुलगतौ इति धातुः श्रूयते तत्र विभागजन्य अधोदेश संयोगः अर्थः इति अत्र अकर्मकः धातुः। तत्र इत्युक्ते मूले तत्र इत्युक्ते विभागसंयोगयोः मध्ये विभागे पञ्चम्यर्थः विशेषणं भवति। धात्वर्थः विभागः प्रत्ययार्थे अन्वेति तथा च एवं बोधः भवति अस्माकं मते। पर्णकर्तृकः वृक्षापादानक विभागजन्य अधोदेश संयोगः इति। अथवा द्वितीयाविभक्त्यर्थविचारे अवसरे मञ्जूषायाम् उक्तं किमिति तत्र यथा उक्तम् अपादानीय पर्णकर्तृकं पतनम् एवं रीत्या तत्रापि अपादानीय पर्णकर्तृकं पतनं नाम द्वितीयाविभक्त्यर्थविचार अवसरे अनया रीत्या समन्वयः तत्र कृतः वर्तते। कर्मकं पतनम् तद्वत्। एवं स्थिते वृक्षात् भूमिं पर्णं पतति इत्यत्र तु पदधातुरेव वर्तते किन्तु अयं धातुः सकर्मकः। एतावता एक एव पतुलगतौ इति धातुः अकर्मकोऽपि भवति सकर्मकोऽपि भवति। केवलं वृक्षात् पर्णं पतति इत्यत्र प्रयोगे धातुः अकर्मकः, वृक्षात् भूमिं पर्णं पतति इत्यत्र तु सकर्मकः इति नागेशोपाध्यायस्य आशयः। एवं स्थिते नैयायिकाः वृक्षात् त्यजति इति प्रयोगवारणाय कञ्चन उपायं प्रदर्शयन्ति। सः उपायः नागेशोपाध्यायेन निराकरितः। वृक्षात् त्यजति इति प्रयोगः उभयोरपि नेष्टः किन्तु प्रयोगवारणोपायः नैयायिकोक्तरीत्या नास्ति इति। वृक्षं त्यजति इत्यादौ विभागानुकूलः व्यापारः अर्थः इति कर्मत्वमेव। वृक्षात् फलं त्यजति इत्यादौ विभागजन्य संयोगानुकूलो व्यापारः अर्थः। स्पन्देः विभागः अर्थः इति वृक्षे स्पन्दते इत्येव। चलतेस्तु आसनाच्चलितः इति प्रयोगात् अस्त्येव विभागार्थकत्वम्। वृक्षात् विभजते इत्यादौ विभागजन्य पूर्वदेश संयोगनाशः अर्थः इति नागेशोपाध्यायस्य पङ्क्तयः। वृक्षं त्यजति इत्यादौ विभागानुकूलव्यापारः अर्थः इति कर्मत्वमेव न तु कदाचिदपि अपादानत्वम्। वृक्षात् फलं त्यजति इत्यादौ विभागजन्य संयोगानुकूलव्यापारः अर्थः। स्पन्दधातोः न विभागः अर्थः इति वृक्षे स्पन्दते इत्येव। चलतेस्तु आसनाच्चलति इति प्रयोगात् अस्त्ये विभागार्थकत्वं। वृक्षाद् विभजते इत्यादौ विभागजन्य पूर्वदेश संयोगनाशो अर्थः। इमाः पङ्क्तयः पूर्वं मया पठिताः एव। पुनरपि किमर्थं पठिताः इत्युक्ते अग्रे एतासां पङ्क्तीनां विवरणं दीयते तत्र एतासां पङ्क्तीनां स्मरणं कर्तव्यं। वृक्षात् त्यजति इति प्रयोगवारणाय नैयायिकाः एवं रीत्या वदन्ति। कथं? फलावच्छिन्नव्यापारः धात्वर्थः इति मते पञ्चम्यर्थविभागजनकत्वान्वयबोधे धातुजन्य
విభాగరూప ఫల అనవచ్ఛిన్న వ్యాపారోపస్థితిర్హేతు తాదృశ అవధిమత్వాన్వయే చ ధాతుజన్య విభాగ ముఖ్య విశేషకోపస్థితిర్హేతు అనయా రీత్యా నమ ఏవం రీత్యా కార్యకారణ భావ స్వీకారేణ వృక్షాత్ త్యజతి ఇది ప్రయోగः నైవ కింటు వృక్షం త్యజతి ఇత్యేవ ప్రయోగः భవతి ఇది తేషాం ప్రతిపాదనం. కింటు తాదృశ ప్రతిపాదనస్య స్వీకారే గౌరవం భవతి. అతః నామ తైః కిముక్తం ఫలావచ్ఛిన్న వ్యాపారः ధాత్వర్థ ఇతి మతే పంచమ్యర్థ విభాగజనకత్వాన్వయబోధే ధాతుజన్య విభాగరూప ఫలానవచ్ఛిన్న వ్యాపారోపస్థితిర్హేతుః తాదృశావధిమత్వాన్వయే చ ధాతుజన్య విభాగ ముఖ్య విశేషకోపస్థితిర్హేతుః ఇత్యేవం రీత్యా महतः कार्यकारणभावस्य स्वीकारापेक्षया लाघवं वर्तते वैयाकरणानां मते. अतः विभागानुकूलः व्यधिकरणव्यापारः धात्वर्थः तथा च अपादानत्वं प्राप्तं स्यात् किन्तु अपादानापेक्षया परत्वात् कर्मसंज्ञा. पश्यन्तु तेषां मते तु नैयायिकानां मते तु विस्तरेण कार्यकारणभावः वक्तव्यः अस्ति. किन्तु लघुना उपायेन यथा विप्रतिषेधे परं कार्यं परत्वात् कर्मसंज्ञा. यदा संज्ञा भवति तां संज्ञां निमित्ते कुर्ति विभक्ति हेतोः द्वितीया विभक्तिरेव तत्र भवति न तु पंचमी. एवं स्थिते शब्दशक्तिप्रकाशिकाकाराः एवं वदन्ति यथा यत्तु तरुं त्यजति इत्यत्र विभागः धात्वर्थः क्रियाजन्य विभागाश्रयत्वेन अपादानत्वमिव धात्वर्थतावच्छेदकी भूतफलत्वेन कर्मत्वमपि. कर्मत्वस्य परत्वात् तस्य बोधिका द्वितीयैव न तु पंचमी तथैव साकाङ्क्षत्वात् अपादान संप्रदान करणाधार कर्मणां कर्तुश्चोभय संप्राप्तो परमेव प्रवर्तते इत्यनुशासनात् तच्चिन्त्यम् इति. नाम मन्ये प्रायः यत्तु इत्यारभ्य इत्यनुशासनात् इति तावत्पर्यन्तं वैयाकरणानां मतं स्वीकृत्य तत् खण्डनार्थं तेषां ग्रन्थः प्रवृत्तः इति. तच्चिन्त्यं नाम एवं रीत्या यत्तु वदन्ति यत् इत्युक्ते प्रायः तेषां मनसि वैयाकरणाः एव स्युः. तच्चिन्त्यं नाम एवं रीत्या अत्र तरुं त्यजति इत्यत्र विभागः धात्वर्थः क्रियाजन्यविभागत्वेन अपादानत्वमिव धात्वर्थतावच्छेदकी भूतफलत्वेन कर्मत्वोऽपि उभयं प्राप्तं कर्मत्वस्य परत्वात् तस्य बोधिका द्वितीयैव न तु पंचमी तथैव साकाङ्क्षत्वात् इत्यादयः पङ्क्तयः नाम अयम् आशयः वैयाकरणानामेव भवति. अनन्तरं तच्चिन्त्यम् इत्युक्तम् एवं रीत्या ते वदन्ति वैयाकरणाः तच्चिन्त्यम् इति. अत्र चिन्त्यत्वं कथम् इत्युक्ते कृष्णकान्तटीकायां ते एवं वदन्ति. शब्दशक्तिप्रकाशकायाः टीका कृष्णकान्तटीका. त्यजेः स्पन्दमात्रे लक्षणस्थले तरोः त्यजति इत्यापत्तिः. एवं वृक्षात् आरुह्य पतति इति वारणाय आहूय दीयते इत्यादौ तादृश नियमस्य व्यभिचरितत्वम् इति चिन्ता बीजम् इति तैः प्रोक्तं कृष्णकान्तटीकायां. तदिदानीं निराकरिष्यते. नागेशोपाध्याय मतानुसारेण शब्दशक्तिप्रकाशकायां चिन्त्यम् इति यदुक्तं चिन्तायाः बीजं च कृष्णकान्तटीकायां यदुक्तं तत् निस्सारम्. तैरेव अनुशासनं प्रमाणतया उपन्यस्तं. तैरेव नैयायिकैः अनुशासनं प्रमाणते उपन्यस्तं. तैरेव सूचित. ततः अपादानम् उत्तराणि कारकाणि बाधन्ते इति
मुनित्रय अनुगृहीतोऽयं नियमः वैयाकरणानां कृते अपादानम् उत्तराणि कारकाणि बाधन्ते इति। अतः वृक्षात् त्यजति इति प्रयोगः भवति वा नो चेत् वृक्षं त्यजति इति प्रयोगः भवति वा इत्युक्ते अपादानसंज्ञापेक्षया परत्वात् कर्मसंज्ञायाः स्वीकारेण द्वितीया विभक्तिः भवति इति अपादान उत्तराणि कारकाणि बाधन्ते इति मुनित्रयेण अस्माकं कृते अनुगृहीतः। अतः नैयायिकरीतिः न साध्वी। वृक्षात् फलं त्यजति इत्यत्र विभागस्य धात्वर्थतावच्छेदकतया पंचम्या विभागबोध अनापत्तिः। वृक्षात् स्पन्दते इति प्रयोगः नैव। एवं स्थिते वृक्षात् स्पन्दते इति प्रयोगं ते दर्शयन्ति। न अत्र धातुः न विभागार्थकः। भवतां मते कदा पंचमी स्यात् विभागार्थकत्वे, किन्तु वृक्षात् स्पन्दति इत्यत्र विभागार्थकः न। अतः अपादानस्य अत्र प्रसंग एव नास्ति। वृक्षे स्पन्दते इति अधिकरणसंज्ञा तन्निमित्तका सप्तमी विभक्तिः। आसनाच्चलितः इति प्रयोगः लोके अस्ति इति हेतोः तत्र चलधातुः विभागार्थकः। कुतः नाम पंचमी तत्र श्रूयते। कस्मिन् अर्थे पंचमी? अपादाने पंचमी। अपादाने पंचमी इत्युक्ते किं चलधातु विभागार्थको वा? विभागार्थक एव। कुतः इत्युक्ते महद्भिः अयं प्रयोगः कृतः आसनात् चलितः इति। अतः अत्र चलधातु विभागार्थकः। वृक्षात् विभजते इत्यत्र विभागजन्य पूर्वदेश संयोग नाशः धात्वर्थ इति हेतोः अत्र अपादानत्वं सिद्ध्यति। अनया रीत्या अस्मिन् पाठे विचारिताः अंशाः एवं सन्ति। आदौ प्रस्तावनायां पूर्वतने पाठे नागेशोक्तम् अपादानलक्षणं प्रस्तुतम्। उपोद्घाते अस्मिन् पाठे विचार्यमाणानाम् अंशानां स्थूलतः सूचना विहिता। ततः अपादानम् उत्तराणि कारकाणि बाधन्ते इति नियमः सदृष्टान्तं विस्तरेण विचारितः। ततः पश्चात् नैयायिकरीत्या पंचम्यर्थप्रतिपादनं तन्निराकरणं च प्रस्तुतम्। एवं वृक्षात् त्यजति इति प्रयोगस्य समर्थनं कृतं जगदीशतर्कालङ्कारैः, किन्तु तेषां मतं निराकृतं। वृक्षात् स्पन्दते इति प्रयोगः न, किन्तु सप्तम्येव वृक्षे स्पन्दते इति। आसनाच्चलितः इत्यत्र तु पंचम्यन्तप्रयोगात् धातोः विभागार्थकत्वम् अङ्गीकर्तव्यमेव इति। वृक्षात् विभजति इत्यत्र विभागजन्य पूर्वदेश संयोग नाशः धात्वर्थ इति हेतोः तत्र अपादान संज्ञा प्रवर्तते एव। इत्येवं रीत्या नैयायिकानां मत निराकरण पूर्वकं वैयाकरण मत रीत्या अत्र अपादान संज्ञा विचारः कृतः इति शम्।